Namaskaram. Happy Navratri to you all. Welcome to episode number 17. Today we will be reciting Adi Shankaracharya's Saundarya Lahari, Shlokams 33 and 34. Please join me. Smaram yonim lakshmi त्रितयमिदमादौ तव मनो निर्धायैके नित्ये निरवधि महाभोग रसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृत धारा हुतिशतैः। शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अत शेषशेषी त्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः।